इति गुह्यतमम् शास्त्रम् इदमुक्तम् मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति श्रीमद्भगवद्गीतायाम् श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः इति गुह्यतमं शास्त्रम् इदम् उक्तं मया अनघा एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यः च भारत इति गुह्यतमम् इति गुह्यतमम् शास्त्रम् इदमुक्तम् मया नख इदमुक्तम् मया नख एतत् बुद्ध्वा बुद्धिमान् स्यात् एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत कृतकृत्यश्च भारत इति गुह्यतमम् शास्त्रमिदमुक्तम् मया नख इति गुह्यतमम् शास्त्रमिदमुक्तम् मया नख एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सो ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् विद्यायाम् विद्यायाम। योगशास्त्रे योगशास्त्र र्जुन संवादे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः हरिः ॐ तत्सत् हरिः ॐ तत्सत्